श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओं नमः पाणिनि कात्यायन पतंजलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो गुरुभ्यः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इदानीं महाभाष्यं पठामः। महाभाष्यस्य प्रथमम् आह्निकं पस्पशाह्निकम् इति अस्य नाम। पशबन्धने इति धातोः उत्पन्नः अयं शब्दः पस्पशा इति। एवञ्च तस्य शब्दस्य अनुबन्धः इत्यर्थः। इदं प्रसिद्धं सर्वस्यापि ग्रन्थस्य आदौ अनुबन्ध विषये कथनमिति, अनुबन्धचतुष्टयस्य प्रतिपादनमिति। विषयः, अधिकारी, तद्वत् सम्बन्धः, प्रयोजनम् इति चत्वारि। एवञ्च तत्सर्वम् अस्मिन् आह्निके अस्मिन् प्रकरणे उच्यते। अतः अस्य आह्निकस्य पस्पशाह्निकम् इति नाम। महाभाष्यं तत्र महाभाष्यग्रन्थस्य कर्ता अस्ति भगवान् पतञ्जलिः। वयं जानीमः प्रथमम् अस्माकं पाणिनीयव्याकरणशास्त्रे आधारभूतग्रन्थः अस्ति अष्टाध्यायी इति। अष्टाध्यायी आचार्य पाणिनि विरचिता। ततः परं वार्तिककारैः कात्यायन महर्षिभिः वररुचि इत्यपर नामधेयैः वार्तिकम् इति प्रणीतं। तदुपरि महाभाष्यम्। एवञ्च त्रिमुनिव्याकरणम् इति अस्य व्याकरणस्य नाम। प्रथमः मुनिः भगवान् पाणिनिः, द्वितीयः मुनिः भगवान् कात्यायनः अथवा वररुचिः, तृतीयः मुनिः भगवान् पतञ्जलिः। प्रथमो ग्रन्थः अष्टाध्यायी सूत्ररूपः ग्रन्थः। द्वितीयः वाक्यम् अथवा वार्तिकम् इति उच्यते, वाक्यरूपं विद्यते। तृतीयः ग्रन्थः महाभाष्यम्। सूत्रस्य लक्षणं जानीमः वयं। तत्र अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इति सूत्रस्य इदं लक्षणं। सूत्रं कथं स्यात्? अल्पाक्षरं स्यात्। अक्षराणि बहूनि न भवेयुः। अल्पाक्षरम् असन्दिग्धं। सूत्रे यानि पदानि सन्ति अथवा यद्वाक्यं विद्यते तानि पदानि तानि वाक्यानि संशयोत्पादकानि न भवेयुः। असन्दिग्धं। संशयविषयः नैव स्यात् सूत्रम्। असन्दिग्धम्। अल्पाक्षरम् असन्दिग्धं सारवत्। तत्र सारभूतं विषयं प्रतिपादयेत् सूत्रं सारवत्। विश्वतोमुखं सारभूतं विषयं प्रतिपादयति इति कारणात् लक्ष्ये कानिचन लक्ष्यानि न त्यजेत्। सर्वेषामपि लक्ष्याणां संग्रहं यथा कुर्यात् तथा स्यात्। विश्वतोमुखम् इति सर्वतोमुखम् इत्यर्थः। सर्वतोमुखम् इत्युक्ते सर्वेषु अपि लक्ष्येषु सम्बन्धः स्यात्, व्याप्तिः स्यात्। अस्तोभम् तत्र व्यर्थं किमपि न स्यात्। सूत्रे इदं व्यर्थतया उक्तम् इति किञ्चिदपि न स्यात्। अस्तोभम्। अनवद्यं च। सर्वमस्ति परन्तु दोषयुक्तं विद्यते इति न स्यात्। न अवद्यम् अनवद्यं दोषयुक्तं न स्यात्। एतादृशं सूत्रम् अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इति सूत्रस्य लक्षणम् एतत्। वार्तिकस्य उक्तानुक्त दुरुक्तार्थ चिंता यत्र प्रवर्तते
तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञाः मनीषिणः इति सूत्रे यदुक्तं तस्यापि अपेक्षितस्थले व्याख्यानं कुर्यात् वार्तिकम्। सूत्रे यदि किञ्चित् अनुक्तं तदपि प्रतिपादयेत् वार्तिकम्। सूत्रे उक्तं परन्तु विषयः दुरूहः विद्यते, तादृशविषयस्य अपि स्पष्टं प्रतिपादनं कुर्यात् वार्तिकम्। उक्त अनुक्त दुरुक्त अर्थचिन्ता इत्युक्ते उक्तार्थचिन्ता। सूत्रे उक्तं स्पष्टं नोक्तम् इति कदाचित् तादृश अर्थं चिन्तयेत् वार्तिकम्। उक्तार्थचिन्ता अनुक्तार्थचिन्ता। सूत्रे न उक्तं तथापि आवश्यकमिति कृत्वा तत् प्रतिपादयेत् वार्तिकम्। अनुक्तार्थचिन्ता दुरुक्तार्थचिन्ता। उक्तानुक्त दुरुक्तार्थचिन्ता इत्युक्ते स्पष्टं नास्ति, अवगन्तुम् अतीव कठिनं विद्यते, अथवा दुरुक्तं कदाचित् दोषः अपि स्यात्। अतः तादृशचिन्ता यत्र प्रवर्तते, तादृशचिन्ता यस्मिन् ग्रन्थे अस्ति तदेव वार्तिकम् इति वार्तिकस्य लक्षणं। भाष्यस्य स्वपदानि च वर्ण्यन्ते, भाष्यं भाष्यविदो विदुः इति तस्य लक्षणं। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः इति प्रथमा पंक्तिः। सूत्रस्य अर्थवर्णनं कुत्र स्यात् इत्युक्ते भाष्ये स्यात्। सूत्रार्थो वर्ण्यते यत्र। सूत्रार्थवर्णनं केन प्रकारेण कुर्यात् इति पृष्टे पदैः सूत्रानुसारिभिः इति वदति। तत्र यानि पदानि आदाय भाष्ये भाष्यकारः व्याख्याति तानि पदानि सूत्रं तावत् अनुसरेत्। सूत्रे विद्यमानानि पदानि अनुसृत्य एव एतानि पदानि भवेयुः। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः इति विद्यते। इत्युक्ते स्वेच्छया वर्णनं न कर्तव्यं। सूत्रकारस्य यः अभिप्रायः तम् अभिप्रायं तत्र विद्यमानपदैः ज्ञात्वा तैः पदैः ये अर्थाः लब्धाः तैः अर्थैः निश्चित्य सूत्रार्थवर्णनं कर्तव्यं। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः। स्वपदानि च वर्ण्यन्ते एतदेव अत्र विशेषः। भाष्ये सूत्रे उक्ताः एव विषयाः भवेयुः, अतिरिक्तः कोऽपि विषयः न स्यात् इति न। अपि तु स्वपदानि इत्युक्ते स्वयं भाष्यकारः एकम् उक्त्वा तस्यापि स्वयं व्याख्यानं कर्तुं शक्नुयात् भाष्यकारः। तादृश अधिकारः अस्ति भाष्यग्रन्थेषु। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति। इदानीम् अस्माकं भाष्यं महाभाष्यम् इति अस्य नाम। महद्वैशिष्ट्यं विद्यते। तत्र तत्र इतरशास्त्रेषु विद्यमानानां भाष्यानां पृथक् पृथक् नाम विद्यते। श्रीभाष्यं, शाङ्करभाष्यम् इत्येवं रीत्या पृथक् पृथक् नाम अस्ति। परन्तु अस्य महाभाष्यमिति नाम। अतः महत्त्वपूर्णः अयं ग्रन्थः, महत्त्वपूर्णम् इदं भाष्यम्। अत एव महच्छब्दः महा इति आत्ममपि तत् श्रूयते, न तु महद्भाष्यमिति। आन्महतः समानाधिकरण जातीययोः इति तादृश महत्त्वसूचक महाशब्दः तत्र विद्यते। महाभाष्यं वा पाठनीयं, महाराज्यं वा शासनीयम् इत्यपि आभाणकं विद्यते। इदं भाष्यम् इदानीं कथमस्ति इत्युक्ते साक्षात् सूत्रस्य व्याख्यारूपेण इदं भाष्यं प्रायः नास्ति। वस्तुतः सूत्रस्य अधः व्याख्यानत्वेन वार्तिकम् अस्ति इति इदानीम् उक्तं।
तस्य वार्तिकस्य उपरि एव इदं व्याख्यानं भाष्यरूपं विद्यते। एवञ्च बहुत्र वार्तिकम् आदाय एव विचारः क्रियते। स्वपदानि च वर्ण्यन्ते इत्युक्तवत् स्वेच्छया अपि बहवो विचाराः अत्र उपलभ्यन्ते। श्रीमद्भगवत्पतञ्जलिमुनिविरचितं महाभाष्यम्, अस्य भाष्यस्य अपि एकं व्याख्यानं विद्यते, तस्य प्रदीपः इति नाम। तस्य व्याख्याता कैयटः इति, कैयटप्रणीतप्रदीपप्रकाशितं महाभाष्यं काननसदृशम् इति कारणत्वात् तत्र विद्यमानानाम् अर्थानां ज्ञानाय प्रकाशः आवश्यकः इति कानने प्रकाशसाहाय्यं विना वस्तूपलब्धिः न भवति। अतः कैयटप्रणीतव्याख्या प्रदीपवती विद्यते इति प्रदीपप्रकाशितं। प्रदीपः यदि स्यात् किञ्चित् काल अनन्तरं प्रदीपस्य ज्वाला तत्र मलिना भवेत्। अतः उद्योतनम् आवश्यकम् इति तदर्थम् उद्योतः इति तदुपरि एका व्याख्या प्रदीपस्य। एवञ्च महाभाष्यं प्रदीपः उद्योतः इति एवं रीत्या अस्ति प्राचीनव्याख्याः। इदानीं पस्पशाह्निकं पठामः। अत्र प्रथमं वाक्यम् अस्ति अथ शब्दानुशासनम् इति। इत्युक्ते अनेन ज्ञानं भवति। अथ इत्युक्ते प्रायः ततः इत्यर्थः स्यात्। शब्दानुशासनम् इत्युक्ते शब्दानाम् अनुशासनं, शब्दानुशासनं। शासनम् अनुशासनं। शासनं नाम विधिः, अनुशासनं नाम अनुविधानं। विधानम् अनुविधानं कः भेदः? विधानम् इत्युक्ते विधिः नाम तत्र पुरतः कः विद्यते इति चिन्तां विना स्वतन्त्रतया यदि किञ्चित् उच्यते तर्हि तदेव विधिः अथवा विधानमिति उच्यते। परन्तु अनुविधानम्, अनुविधिः, अनुशासनम् इत्युक्ते लक्ष्ये यत् विद्यते तदनुरोधेन किञ्चित् कथनमेव अनुशासनम् अथवा अनुविधिः इति। एवञ्च अनुशासनम् इति नामधेयेन एव एतत् ज्ञायते। एतत् व्याकरणम्। एवञ्च व्याकरणशास्त्रस्य अनुशासनम् इति नाम इति अवगच्छामः। अनुशासनम् इति नामकरणात् लोके पूर्वं ये सन्ति शब्दाः, प्रयोगे सन्ति, तेषां शब्दानां प्रयोगानुरोधेन एव अनुविधानं क्रियते, न तु स्वेच्छया विधानं किञ्चित् इति ज्ञायते। अत एव प्रयुक्तानाम् इदम् अन्वाख्यानम् इति बहुत्र श्रूयते। एवञ्च नूतनतया शब्दानाम् उत्पत्तिः व्याकरणशास्त्रेण न क्रियते। लोके प्रयुक्तानां प्रयुज्यमानानां शब्दानां ज्ञानार्थं कश्चन उपायः विधीयते। अत एव अनुशासनम्। एवञ्च अथ शब्दानुशासनम् इति नाम करोति। इदं च वाक्यं कस्य? आचार्य पाणिनिमहर्षेः वाक्यं वा एतत्, अथवा भगवतः पतञ्जलिमुनेः वाक्यं वा इति विप्रतिपत्तयः सन्ति। तथापि अत्र भाष्यकाराणामेव इदं वाक्यम् इति एवं स्वीकृत्य एव उपरि बहवः विचाराः प्रवर्तन्ते। अथ शब्दानुशासनम् इति प्रथमं वाक्यं भगवतः पतञ्जलिमहर्षेः। इदानीं तस्यापि व्याख्या किमुक्तं? स्वपदानि च वर्ण्यन्ते इति उक्तं किल। एवञ्च स्वयमेव किञ्चित् उक्त्वा तस्य व्याख्यां स्वयमेव कर्तुं शक्नोति इति उक्तम्। इदानीम् अथ शब्दानुशासनम् इत्यत्र अथ शब्दस्य कः अर्थः इति विचारः। अथ इति अयं शब्दः अधिकारार्थः। इतरशास्त्रेषु अथ शब्दः तत्तत् शास्त्रानुरोधेन भिन्न भिन्न अर्थे प्रयुज्यते। अथ शब्दः, अथ शब्दस्य भिन्न भिन्न अर्थाः
अभिप्रायाः तात्पर्यानि वर्णितानि इतरशास्त्रेषु। अत्र अथशब्दस्य कः अर्थः इति जिज्ञासायां वदति। अथ इति अयं शब्दः, अत्र प्रयुज्यमानः अयं शब्दः अधिकारार्थः प्रयुज्यते। इत्युक्ते अधिकारार्थः, अधिकारार्थः, अधिकारः नाम कः? अधिकारः नाम प्रारम्भः, आरम्भः इत्यर्थः। एवञ्च अधिकारार्थः नाम आरम्भार्थकः। आरम्भार्थकः इत्यत्र किञ्चित् वैशिष्ट्यं विद्यते, कश्चन विशेषः। आरम्भार्थः इत्युक्ते इदानीं घटः इति शब्दः कम्बुग्रीवादिमदर्थः, कम्बुग्रीवादिमदर्थकः इत्युक्ते घटशब्दस्य वाच्यः अर्थः कम्बुग्रीवादिमान् इति ज्ञायते। तद्वत् अत्र न। अथशब्दः अधिकारार्थः इत्युक्ते अथ इति शब्दस्य अधिकारः इत्यर्थः। एवञ्च अधिकारः घटशब्दस्य वाच्यार्थः। यथा वा घटशब्दस्य वाच्यार्थः कम्बुग्रीवादिमान्, तद्वत् अथशब्दस्य वाच्यार्थः अधिकारः इति भ्रमः स्यात्, परन्तु तथा नास्ति। अत्र अधिकारार्थः इति भाष्य पंक्तिः विद्यते किल, तत्र अर्थशब्दस्य फलम् इति, फलम् इत्यर्थे अर्थशब्दः प्रयुज्यते, प्रयुक्तः। एवञ्च अर्थशब्दस्य फलं प्रयोजनम् इत्यर्थः। एवञ्च अथशब्दः अधिकारप्रयोजनः प्रयुज्यते। कः अर्थः इत्युक्ते इदानीम् अथशब्दः माङ्गलिकः इति अन्यत्र श्रूयते। माङ्गलिकः नाम मङ्गलवाचकः इति न, अपि तु मङ्गलसूचकः इति निर्णयः। आरम्भे कर्मणः आरम्भे घण्टां ताडयामः अथवा वाद्यं घोषयामः। वाद्यघोषः मङ्गलस्य सूचकः, घण्टानादः मङ्गलस्य सूचकः। मङ्गलम् इति अर्थं न प्रतिपादयति घण्टाघोषः। यदि मङ्गलम् इति वक्तव्यं तर्हि घण्टाघोषः नैव कर्तुं शक्नुयात् कश्चन। घण्टाघोषं कृत्वा मङ्गलम् इति अर्थम् अहम् उक्तवान् इति कोऽपि वक्तुं न शक्नुयात्। एवञ्च यथा वा घण्टाघोषः अथवा मङ्गलवाद्यम् एतत् सर्वं तावत् मङ्गलसूचकं विद्यते, तद्वत् अथशब्दः मङ्गलसूचकः इति अन्यत्र इतरशास्त्रेषु व्याख्यातं। तद्वत् अत्र भगवान् पतञ्जलिः वदति अथशब्दः आरम्भसूचकः इति। अतः अर्थशब्दः प्रयोजनार्थे प्रयुज्यते। अथ इत्ययं शब्दः अधिकारार्थः इत्युक्ते प्रारम्भसूचनार्थः, प्रारम्भसूचनफलः प्रयुज्यते। तेन मिलित्वा कः अर्थः? अथ शब्दानुशासनं मिलित्वा वाक्यस्य कः अर्थः? शब्दानुशासनं नाम शास्त्रम् अधिकृतं। शब्दानुशासनम् इति शब्दस्य शब्दानुशासनम् इति अर्थः, शब्दानाम् अनुविधानम् इत्यर्थः। अथ इति शब्दः प्रयुक्तः इति कारणात् अस्माकं कीदृशं ज्ञानं शब्दानुशासनम् इदानीं यदा वा वाद्यघोषः तदानीं तत्र सः आरब्धः, तत् कर्म आरब्धं, समारोहः समारब्धः इति यथा वा ज्ञानं, तद्वत् शब्दानुशासनम् इति केवलम् उक्ते शब्दानुशासनम् आरब्धं वा न वा इति संशयः स्यात्। यदा वाद्यघोषेण साकं किञ्चित् उच्यते तदानीम् आरब्धम् इति यथा वा ज्ञानं, तद्वत् अथशब्दानुशासनम् इति अथशब्देन साकं प्रयोगेन शब्दानुशासनं नाम शास्त्रम् अधिकृतम् इति ज्ञानम् अस्माकं भवति। शब्दानुशासनं नाम शास्त्रम् अधिकृतं, वेदितव्यं, समाप्तम्। इदानीं शब्दानुशासनम् इत्युक्ते शब्दानाम् अनुशासनम् इति अस्ति। तर्हि तत्र संशयः। शब्दाः इत्युक्ते शब्दः इति अयं शब्दः अतीव सामान्यभूतः। इदानीं तत्र कश्चन रौति, तस्य रवस्य अपि शब्दः इति नाम। इदानीं यन्त्रं शब्दं करोति, यन्त्रात् ध्वनिः आगच्छति,
सोऽपि ध्वनिः शब्दः इत्युच्यते। मम मुखात् ध्वनयः आगच्छन्ति, एतेपि शब्दाः इत्युच्यन्ते। इदानीं वेदपाठकाले ध्वनयः आगच्छन्ति, तेपि शब्दाः। अतः शब्दः इति शब्दः सामान्यः। शब्दानुशासनम् इत्युक्ते केषां शब्दानाम् अनुशासनं भवति? किम् एतादृशध्वनीनाम् अनर्थकध्वनयः, यन्त्रात् ध्वनिः आगच्छति, तत्र पक्षी रौति तदानीं ध्वनिः आगच्छति, ते ध्वनयः अनर्थकाः। मम मुखात् ये शब्दाः ये ध्वनयः आगच्छन्ति ते सार्थकाः। वेदपाठकाले ये ध्वनयः आगच्छन्ति तेपि सार्थकाः। एवं बहुविधशब्दाः सन्ति, तेषां शब्दानां मध्ये कस्य अथवा कीदृशस्य शब्दस्य अनुशासनम् अत्र प्रचलति इति संशयः। तद् वदति केषां शब्दानां। वस्तुतः शब्दानुशासनम् इति समस्तं पदं विद्यते। यदि समस्तं पदं तर्हि शब्दानुशासनं कीदृशं शब्दानुशासनम् इत्येवमेव आकाङ्क्षा उदयात्। तथापि शब्दानाम् अनुशासनं शब्दानुशासनम् इत्येव तत्र विग्रहः इति कृत्वा तत्र एकदेश शब्दानुशासनम् इति समस्तपदे एकदेशः शब्द इति तस्य अर्थः, तस्य अर्थविषये जिज्ञासा भवति केषां शब्दानाम् इति। केषां शब्दानाम् इति आक्षेपभाष्यं। समाधानभाष्यं लौकिकानां वैदिकानां च इति। लौकिकानां शब्दानां वैदिकानां शब्दानां च। एवं च लोके विद्यमानाः शब्दाः वेदे विद्यमानाः शब्दाः, अथवा लोके विदिताः शब्दाः वेदे विदिताः शब्दाः। लोके विदिताः शब्दाः इत्युक्ते प्रयोगे एतावन्तः एव शब्दाः सन्ति, एतदतिरिक्ताः शब्दाः न सन्ति इति गणनं कृत्वा एतावन्तः शब्दाः एतावतां शब्दानां तावत् अनुशासनम् इति तादृशरीत्या लोके विदिताः लौकिकाः, वेदे विदिताः, वेदेपि शब्दाः एवमेव सन्ति। एवं लौकिकानां वैदिकानां च अनुशासनम् इति उत्तरं। लौकिकानां वैदिकानां च। अनेन उत्तरेण किं ज्ञायते? अनर्थकध्वनीनाम् अत्र अनुशासनं न क्रियते। इदानीं पक्षिरवः अस्ति, तद्वत् यन्त्ररवः अस्ति, वाद्यरवः अस्ति, घण्टारवः अस्ति, तेषाम् अनुशासनं न क्रियते। तद् लौकिकानां वैदिकानां च इति। किञ्च लौकिकानां वैदिकानां च इति उक्तत्वात् केवलं वैदिकानामेव शब्दानाम् अनुशासनं प्रातिशाख्यादिग्रन्थेषु अथवा शाकटायनादि व्याकरणेषु तदेव उपलभ्यते। अत्र तावत् लौकिकानाम् इत्युक्तत्वात् अत्र न केवलं वैदिकाः शब्दाः व्याख्यायन्ते अपि तु लौकिकाः अपि इति उच्यते। तर्हि तेभ्यः व्याकरणेभ्यः अस्य व्याकरणस्य वैशिष्ट्यं। तेषु तावत् पृथक् पृथक् एकमेक कुत्रचित् लौकिकशब्दाः एव व्याख्यायन्ते, कुत्रचित् शास्त्रीयशब्दाः वैदिकशब्दाः एव। अत्र तावत् एतदुभयम् इत्युक्तत्वात् इतरशास्त्रेभ्यः अस्य शास्त्रस्य वैशिष्ट्यम् इति ज्ञायते। अत एव लौकिकानां वैदिकानां च इति। तत्रापि लौकिकानां वैदिकानाम् इति प्रथमं वस्तुतः व्याकरणशास्त्रं वेदाङ्गं। व्याकरणशास्त्रं वेदाङ्गम् इति तत्र शिक्षा व्याकरणं छन्दः इत्यादि प्रामाण्यवचनेन अस्माभिः ज्ञायते। यदि वेदाङ्गं तर्हि अस्मिन् व्याकरणे प्रधानभूताः मुख्याः वैदिकाः एव शब्दाः भवेयुः। किमर्थं लौकिकाः इति प्रश्नः स्यात्। किमर्थं प्रथमं लौकिकानाम् इत्युक्तं, वैदिकानां लौकिकानाम् इति किल वक्तव्यम् इति प्रश्नः स्यात्। परन्तु तत्र लौकिकशब्दज्ञान अनन्तरमेव वैदिकानां शब्दानां ज्ञानं भवति इति। वैदिकशब्दाः लौकिकशब्दज्ञानपूर्वकाः इति तत् सूचनाय लौकिकानाम् इति तत् प्रथमम् उक्तं। परन्तु मुख्यता कस्य इत्युक्ते वैदिकानामेव भवतु। तदनन्तरं वदति लौकिकाः शब्दाः नाम के नाम लौकिकाः शब्दाः इत्युक्ते लौकिकशब्दान् विवृणोति। लौकिकाः तावत् इति शब्दस्य प्रथमम् इत्यर्थः।
एवञ्च प्रथमं लौकिकान् शब्दान् अहं वदामि। प्रथमं लौकिकाः शब्दाः उदाह्रियन्ते। के ते लौकिकाः? गौः, अश्वः, पुरुषः, हस्ती, शकुनिः, मृगः, ब्राह्मणः इति एते सर्वे शब्दाः लौकिकाः। वैदिकाः खल्वपि इति वैदिकाः अपि शब्दाः उदाह्रियन्ते। के ते वैदिकाः? शन्नो देवीर्भिट्टगे इषेत्वोर्जेत्वा अग्निमेले पुरोहितम् अग्न आयाहि वीतये। शन्नो देवीर्भिट्टगे इति अथर्वणवेदवाक्यम्। इषेत्वोर्जेत्वा इति यजुर्वेदः। अग्निमीले पुरोहितम् इति ऋग्वेदः। अग्न आयाहि वीतये इति सामवेदः। एवञ्च चत्वारः अपि वेदाः उदाहृताः भवतु। इदानीं तत्र कः भेदः? लौकिकाः इत्युक्ते गौः अश्वः इति उदाहृतं। वैदिकाः इत्युक्ते शन्नो देवीः इति उदाहृतं। कः भेदः उभयोर्मध्ये? एवं कथनेन किं वा सिद्ध्यति इति पृष्टे इदानीं यन्त्रध्वनिः अपि लोके एव विद्यते। वाद्यघोषः, वाद्यध्वनिः अपि, वाद्यरवः अपि लोके एव विद्यते। सोऽपि लौकिकः वा इति चेत् न। एवं वर्णघटित वर्ण अनुपूर्वीसहिताः ये सन्ति ते एव। इदानीं ते अव्यक्ताः सन्ति। यन्त्रात् यः ध्वनिः आगच्छति तत्र ध्वनीनां व्यक्तता नास्ति। इत्र प्रथमम् एतादृशध्वनिः, अनन्तरम् एतादृशध्वनिः इति निश्चित्य एकः वक्तुं न शक्नुयात्। एकः एवं वदेत्, अन्यः अन्यथा वदेत्। अतः तद्वत् वाद्यघोष इत्यादिषु तावत् आनुपूर्वी ज्ञानं नास्ति। अतः अव्यक्तशब्दाः इत्युच्यन्ते। गौः अश्वः इत्यत्र एते व्यक्तशब्दाः अत्र व्यक्तवर्णाः सन्ति इति कृत्वा एतादृशशब्दाः एव अत्र विषयीभूताः इति ज्ञेयम्। अत एव गौः अश्वः पुरुषः इति एतद् उदाहृतं भवतु। गौः अश्वः इत्यस्य शन्नो देवीः इति उभयोर्मध्ये कः भेदः इति प्रश्नः। तदानीं किमर्थं तथा एवम् उक्तम् इत्युक्ते पश्यन्तु, गौः अश्वः पुरुषः इत्यत्र पृथक् पृथक् पदानि सन्ति। तेषां पदानां परस्परम् अन्वयः सम्बन्धः नास्ति। गौः इति पृथक् अर्थबोधकः, अश्वः इति पृथगत्वबोधकः, पुरुषः इति पृथक् अर्थबोधकः। एवञ्च लोके पृथक् पृथक् पदानि सन्ति। संस्कृत्य पदानि अन्वाख्यायन्ते इति उपरि वक्ष्यति आचार्यः। एवञ्च पृथक् पृथक् सन्ति। वेदवाक्यं कथमस्ति इत्युक्ते शन्नो देवीर्भिट्टगे इति आनुपूर्वी पदानुपूर्वी सहितं विद्यते। शन्नो देवीः इत्यत्र शं नः इति अस्ति। तत्र नः शम् इति परिवर्तयितुं न शक्नुमः। शं नः देवीः इत्युक्ते प्रथमं शम् इति स्यात्, तदनन्तरं नः इति पदं, तदनन्तरं देवीः इति पदं। सा एव अनुपूर्वी, पदानुपूर्वी तथैव स्यात्, शन्नो देवीर्भिट्टगे इति। एवञ्च इदमेव लौकिकशब्दानां वैदिकशब्दानां च मध्ये भेदः। लोके तावत् शब्दानां क्रमः यथा कथञ्चित् भवितुमर्हति। तत्र पृथक् पृथक् वाक्यानि सन्ति। वाक्यानामेव योजनेन पृथक् पृथक् पदानि सन्ति। पदानां योजनेन वाक्यानि सम्भवन्ति। कुत्र? लोके। वेदे तावत् पृथक् पृथक् पदानि सन्ति। पदानां योजनं कृत्वा एव तत्र वाक्यानि उत्पद्यन्ते इति नास्ति। प्रथममेव इत्युक्ते उपलब्धिवेलायामेव तथा एव उपलभ्यन्ते इति तत्र वेदमन्त्राणां भेदः। अन्यः भेदः कः इत्युक्ते लोके एतेषां तावत् स्वरः नास्ति, वेदे स्वरः अस्ति। अतः गौरश्वः पुरुषो हस्ति, शकुनिः मृगः ब्राह्मणः इति पृथक् पृथक् पदानि। यथा कथञ्चित् अश्वः पुरुषः हस्ति गौः इति अपि प्रयोक्तुं शक्नुमः। वैदिकाः इत्यत्र तथा न सम्भवति इति तदर्थम् एवम् उक्तं। किञ्च शन्नो देवीः इति प्रथमम् अथर्वणवेदः उदाहृतः इति कारणात् प्रायः महर्षि पतञ्जलिमहर्षेः स्वकीयः वेदः, स्वकीयशाखा अथर्वणः भवितुमर्हति इति एतावता इदम् अधिवेशनं समापयामि। श्रीगुरुभ्यो नमः।